श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनाम् करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशि विनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषितां अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वालासमायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीं अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनाम् श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशि विनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषितां अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वालासमायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीं अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनाम् श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशि विनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं
वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीम् अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्या प्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनाम् श्री अमावस्या सर्वदोषशान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमोराशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीम् अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्या प्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनाम् श्री अमावस्या सर्वदोषशान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमोराशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीम् अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्या प्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनाम् श्री अमावस्या सर्वदोषशान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमोराशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भय
मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनां श्री अमावस्या सर्वदोषशान्तिस्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमोराशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचनां श्री अमावस्या सर्वदोषशान्तिस्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमोराशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं
सर्वदोषशयो भवेत् ग्रहपीडा भयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचना श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीं अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषशयो भवेत् ग्रहपीडा भयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचना श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीं अग्निज्वाला समायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीं अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषशयो भवेत् ग्रहपीडा भयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां रक्तलोचना श्री अमावस्या सर्वदोष शान्ति स्तोत्रम् नमामि कालवदनां करालां रक्तलोचनाम् अमावास्यामयीं देवीं तमो राशिविनाशिनीं शून्यमार्गस्थितां देवीं गुह्ययोगनिषेवितां दिगम्बरां महाघोरां प्रणमामि भयङ्करीं कपालमालिनीं देवीं मुक्तकेशीं महाबलां शंशानवासिनीं वन्दे सर्वसिद्धिप्रदायिनीं कालरात्रिं महादेवीं प्रेतासनसमन्वितां खड्गकेटकधारिणीं नमामि रिपुमर्दिनीं त्रिनेत्रां रक्तवसनां नागयज्ञोपवीतिनीं महामायां महाकालीं वन्दे तां भैरवप्रियां यज्ञकोटिप्रतीकाशां सूर्यकोटिसमप्रभां
चन्द्रकोटिशितां देवीं नमामि परमेश्वरीं योगिनी गणसंयुक्तां सिद्धविद्याविशारदां भैरवीं भयनाशिनीं वन्दे तां मन्त्ररूपिणीं रक्तचन्दनलिप्ताङ्गीं मुण्डमाला विभूषिताम् अट्टहासप्रियां देवीं नमामि विश्वमोहिनीम् अग्निज्वालासमायुक्तां दैत्यान्तकविनाशिनीं कालदण्डधरां देवीं वन्दे लोकभयङ्करीम् अमावास्याप्रियां देवीं सर्वगुह्यस्वरूपिणीं भक्तानां हितकर्त्रीं तां नमामि जगदम्बिकाम् अनेन स्तोत्रपाठेन सर्वदोषक्षयो भवेत् ग्रहपीडाभयं दुःखं शान्तिमायाति सर्वदा नमामि कालवदनां करालां